संस्कृत ई पाठशालायां भवतां भवतीनां च स्वागतं वर्तते। मम नाम प्रोफेसर महेश प्रसाद सिलोडी वर्तते। अहम अधुना श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सांख्य योग विज्ञान केंद्रे अध्यक्षपदं निर्वहामि। सहैव इदानीं दर्शनसंकाय प्रमुख पदमपि धारयामि। अद्य भवतां समक्षं योग दर्शन विषयम् अधिकृत्य चर्चा भविष्यति। यद्यपि योग दर्शनेन सह सांख्य दर्शनस्यापि तत्र समवायः वर्तते, अतएव सांख्ययोगः इति सहैव जना कथयन्ति। भारतीय आस्तिक दर्शनेषु सांख्य योग दर्शनस्य सुमहत् स्थानं वर्तते। नास्ति सांख्य समं ज्ञानं नास्ति योग समं बलम्। अत्र वः संशयो मा भूत् ज्ञानं सांख्यं परं मतम् इति महाभारतादि वचनेषु स्पष्टं भवति कि वस्तुतः सांख्यशास्त्रे यत् किञ्चिदपि वर्तते तत् ज्ञानस्वरूपं। योगशास्त्रे यत् किञ्चित् वर्तते तत्र कर्मरूपेण बलरूपेण स्वीक्रियते। यथा उभाभ्याम् एव पक्षाभ्यां यथाखे पक्षिणां गति, अर्थात यथा पक्षिणः उभाभ्यां पक्षाभ्याम् एकस्थानात् अपरस्थानं गच्छन्ति, तथैव जनापि सांख्ययोगशास्त्रमाध्यमेन मुक्तिं प्राप्नुवन्ति। परमत्र योगशास्त्रस्य चर्चा प्रारभ्यते। इदानीं योगशास्त्रस्य चर्चा भिन्नभिन्नरूपेण तत्र परिभाषिता। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः स्वकाले नेह महता योगो नष्टः परन्तप। ते कथयन्ति अर्जुनं प्रति, योगशास्त्रं पुरा एव आसीत्, मध्येपि आसीत्, अधुनापि वर्तते, परं कालसंयोगेन योगः मध्ये वस्तुतः तत्र नष्टप्रायभूतः अभवत्। परं योगशास्त्रं तत् परम्परानुसारेण येन केन प्रकारेण तत्र अस्माकं समक्षम् इदानीमपि सुष्ठुरूपेण सम्यक् रूपेण तत्र वर्तते। वेदेषु पुराणेषु स्मृतिषु महाभारते गीतायां च योगशास्त्रस्य चर्चा बहुधा कृता। भगवता पतञ्जलिना योगशास्त्रं तत्र सुष्ठुरूपेण क्रमबद्धरूपेण सूत्ररूपेण गुम्फितं वर्तते। योगशास्त्रं भगवता पतञ्जलिना तत्र चतुर्षु पादेषु प्रथमं तत्र पादः समाधिपादः, द्वितीयः साधनपादः, तृतीयः विभूतिपादः, चतुर्थः कैवल्यपादः। योगशब्दः युजसमाधौ इति धातोः घय प्रत्यये जाते सति निष्पन्नो भवति। पाणिनीय व्याकरणानुसारेण युजर्योगे युज संयमने इति धातुभ्याम् अपि योगशब्दः व्युत्पाद्यते। अत्र युजसमाधौ एव योगस्य प्रयोगो अभीष्टः। संस्कृतवाङ्मये धातुत्रयेण व्युत्पादितस्य योगशब्दस्य बाहुल्येन प्रयोगः कृतः। यान् अधिकृत्य जनाः स्वाभिरुचिना योग्यतायाश्च अर्थं कुर्वन्ति। गीतायां पदे पदे योगशब्दस्य प्रयोगो विहितः। वर्तमाने योगशास्त्रस्य उपयोगिता सम्पूर्णचराचरे दृष्टिगोचरा भवति। सर्वाणि शास्त्राणि अस्य योगशास्त्रस्य उपयोगितां निर्विरोधेन स्वीकुर्वन्ति। न केवलं भारतदेशे अपितु विश्वेस्मिन् योगम् औषधरूपेण स्वीकृतं। दूषितेस्मिन् जगति योगशास्त्रं प्रति सर्वेषां जनानां लोकप्रियता नितान्तं वर्धते। यावत् संसारात् वैतृष्ण्यं न जायते तावत् आत्मदर्शनं
न संभवतीति। नास्ति बुद्धि रयुक्तश्च न चायुक्तस्य भावना। योगदर्शने भक्तिमार्गस्यापि उल्लेखो वर्तते। क्रियायोगे तपः स्वाध्यायेश्वर प्रणिधानानां समावेशः प्राप्यते। तपः स्वाध्यायेश्वर प्रणिधानानि क्रियायोगः पातंजल योगदर्शनस्य साधनपादस्य प्रथमं सूत्रं वर्तते। ईश्वर प्रणिधानं भक्तेः पराकाष्ठा अस्ति। ईश्वरे परमगुरोः सम्पूर्णकर्मणा तत्फलानां च समर्पणम् ईश्वर प्रणिधानम् अस्ति। वस्तुतस्तु भक्तिः ज्ञानं क्रिया एतानि योगांगानि सन्ति। श्रद्धा भक्तिः ध्यानं योगादभैः कैवल्योपनिषदि। वेदेषु उपनिषत्सु महाभारते गीतादि ग्रन्थेषु योगविद्या अध्यात्मविद्या पराविद्या ब्रह्मविद्या इत्यादि नामाभिधीयते। योग एव अनीश्वरं दिव्यजीवनम्। यदि पुरुषः योगाभ्यासे सततं प्रवर्तते तर्हि तस्य अमृतरूपिणो एषा योगविद्या जन्ममृत्युं जेतुं समर्था भवति। स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् इति गीता वचनानुसारेण योगधर्मस्य स्वल्पोऽपि अभ्यासः महतो भूत्वा मुक्तिं प्रयच्छति। इमं व्यवसते योगं प्रोक्तवानामप्ययम्। इत्युक्ता भगवता श्रीकृष्णयोगस्य अविनाशित्वं सूचितं। योगदर्शने भवप्रतयो विधेः प्रकृतिलयानाम् इति सूत्रेण एतदेव प्रतिपादितं। योगसंस्काराणां चित्ते सम्प्रमोषः न भवति। यतो हि ध्यानजन्यः इमे संस्कारा। अत एव योग एव परं मुक्तेः मार्गः। योगशिखोपनिषदि योगात् परतरं पुण्यं योगात् परतरं शिवम् योगात् परतरं सूक्ष्मं योगात् परतरं नहि। योगकुण्डलिनी उपनिषदि लिखितम् अस्ति। समाधि एकेन समम् अमृतं यान्ति योगिनः यथाग्निदारुमध्यश्च न तिष्ठेन्मथनं विना चाभ्यास योगेन ज्ञानदीपस्तपो नहि घटमध्यगतो दीपो बाह्ये नैव प्रकाशते। योगदर्शनस्य परम्परा प्रसिद्धः एवं आचार्याः के सन्ति तेषाम् अत्र परिचयः दीयते। योगस्य आदिवक्ता हिरण्यगर्भः इति महाभारत याज्ञवल्क्योर्वचनं। किन्तु अयं हिरण्यगर्भः क आसीत् इत्यत्र नैकमत्यम् इतिहासकर्तॄणां। केचन कपिलदेव एव हिरण्यगर्भः इति स्वीकुर्वन्ति। महाभारतेऽपि हिरण्यगर्भवर्णनं प्राप्यते। येन ज्ञायते विभुनां परमात्मना एव योगतत्त्वस्य प्रथमोपदेशो विहितः। हिरण्यगर्भो योगस्य वक्ता नान्यः पुरातनः याज्ञवल्क्यस्मृतो। एवं च श्रीमद्भगवद्गीतायाम् अस्य दृढा परम्परा ज्ञानं लभ्यते। एवं विवशते योगं प्रोक्तवाहनामव्ययं विवस्वान् मनवे प्राह मुनिरिक्ष्वाकवे ब्रवीत्। तद्वचनानुसारेण भगवता विवशते सूर्याय अयम् अव्ययः योगः प्रथमम् उपदिष्टः। विवशता मनुनां प्राप्तः मनु इक्ष्वाकवे इमम् अब्रवीत्। भगवता पुनः अर्जुनं प्रति उपदिष्टः स्वकालेनेन महता योगो नष्टः परन्तप इति। उपनिषत्सु अन्य योगिग्रन्थेषु भगवता शिवेन ब्रह्मादिदेवेभ्यो पार्वती च योगोपदेशस्य प्रमाणं लभ्यते। नाथयोगपरम्परायाः भगवान् शिवादिगुरो अस्ति। मत्स्येन्द्रनाथादिनाथसिद्धानां शक्तिस्त्रोत्रः सदाशिव एवेति। योगपरम्परा आगमनिगमभेदेन धाराद्वयेन प्रवाहिता आसीत्। आगमपरम्परायाः प्रवर्तकः भगवान् सदाशिवः वर्तते। इयं धारा हठयोग, पाशुपतयोग, सिद्धयोग नाम्ना प्रवाहिता अभूत्। नाथसम्प्रदाये मत्स्येन्द्रनाथः गौरक्षनाथः प्रभृतयः 84 योगिनः बभूव। निगममार्गः वेदप्रतिपादको वर्तते। उपनिषदः वेदानाम् अन्तिमभागाः वर्तन्ते। अत्र योगस्य कृते पुरा आत्मविद्या पराविद्या आदि शब्दाः प्रयुज्यन्ते। योगशब्दस्य स्पष्टतरः प्रयोगो आधिक्येन श्वेताश्वरोपनिषदि प्राप्यते। भगवता महर्षि पतञ्जलिना अथ योगानुशासनम् इत्यनेन योगस्य गुरुपरम्परायाः परिचयो दत्तः। महर्षि पतञ्जलि योगसूत्रग्रन्थे योगसिद्धान्तान् सूत्रैः निर्वद्य योगपरम्परां दृढाम् अक्षुण्णां च कृतवान्। अन्यान्यं ग्रन्थः योगदर्शनमिति नाम्ना दर्शनेषु प्रसिद्धः समादृतः च। महर्षि व्यासः योगसूत्रभाष्यकृता भगवान् महर्षि व्यासः वर्तते। संस्कृतवाङ्मये व्यासनामेति अतिशयः विवादास्पदं वर्तते। महाभारतम् 18 पुराणानि 18 उपपुराणानि वेदान्तसूत्रं योगसूत्रस्य भाष्यकारः वेदान्तसूत्राणां रचयिता एक एव वर्तते इति सामान्य अध्येतॄणां मतं। परन्तु आधुनिक विदुषाम् आलोचकादि इतिहासकाराणां मतं भिन्नम् अस्ति। प्राचीनकाले विदुषां विशिष्टानुक्रमक परम्परायां सर्वप्रतिष्ठित विद्वान् व्यासनाम्ना विधीयते। यथा शंकराचार्य परम्परा वर्तते। भगवान् शंकराचार्य पदवत् व्यास एकं पदविशेषं वर्तते। देवी भागवत का भगवता वेदव्यासेन योगसूत्राणामुपरि भाष्यं सारगर्भेण प्रतिपादितं। भाष्यकारेण योगसूत्रस्य सिद्धान्तानां विवेचनं सजीवतया प्रसादगुणेन च कृतमस्ति। पातञ्जलियोगसूत्राणां रहस्य अवगमनाय व्यासभाष्यं प्रवेशद्वारम् अस्ति। योगसूत्रकारः महर्षि पतञ्जलि। भूतलेऽस्मिन् पतञ्जलिनामक धारिणो अनेके आचार्या अभवन्।
यथा सूत्रकारः, निदानसूत्रकारः, महाभाष्यकारः, परमार्थसारकारादयश्च लिखितमस्ति। शब्दानुशासनं विदधता पातञ्जलि कुर्वता वृत्तिराजमृगाङ्गसंज्ञकमपि व्यातन्वता वैद्यके वाक्चेतो वपुषा मता फणिवृतां भर्तेव येनोद्धृतं स्तस्य श्रीरणरङ्गमल्लनिवृते वाचो जयन्तुज्जलः। भर्तृहरिभिर्पि वाक्यपदीये एतदेव स्वीकरोति। वाक्यपदीये व्याख्याकारः पुष्यराजोऽपि चिकित्साशास्त्रं, लक्षणशास्त्रम्, अध्यात्मशास्त्राणां त्रयाणां रचनाकारः महर्षि पतञ्जलिरेव अस्ति। अत एव चक्रपाणिनां चरकटीकायां मङ्गलाचरणे लिखितमस्ति, योगिन चित्तस्य पदेन वाचा मलं शरीरस्य वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽहम्। तत्र महर्षि पतञ्जलि स्थितिकालः सूत्राणां च रचनाकालश्च इति विषये प्रकाशयामि। महाभाष्यकार सूत्रकारयोः कालनिर्धारणे च कापि समस्या नैव वर्तते। व्याकरणमहाभाष्ये पर्याप्तानि सूत्राणि स्थितिकालनिर्धारणे सहायकाः वर्तन्ते। महाभाष्ये पतञ्जलिना शुङ्गवंशीयनृपः पुष्यमित्रस्य महायज्ञस्य वर्णनं कृतं, यत्र अनेके पुरोहिताः समागताः आसन्। पतञ्जलिः अस्य यज्ञस्य आचार्यः आसीत्, अतः निश्चयेन पतञ्जलिः पुष्यमित्रस्य समकालीनः आसीत्। ऐतिहासिकानुसारेण पुष्यमित्रस्य सिंहासनारोहणस्य कालः ईस्वी पूर्व ततः 85-100तमे ख्रीष्टाब्दे आसीत्। अतः तस्य शासनकालः 26-वर्षीयः आसीत्। अतः तस्य शासनकालः 85-100 ईशापूर्वं स्वीक्रियते। एतयोः कालक्रमयोः मध्ये एव पतञ्जलिना महाभाष्यं योगसूत्रं च विरचितम्। अनन्तरं तत्र व्यासरचित व्यासभाष्ये वाचस्पतिमिश्रस्य टीका वर्तते, अत्रापि प्रकाशयामि। व्यासभाष्योपरि तत्त्ववैशारदी नामक टीकायाः कर्तो कुलचक्रचूडामणिः सुरभारते भरतपुत्रश्च 12 दर्शनकाननपञ्चाननश्च वाचस्पतिमिश्रस्य सर्वातिशायी सर्वप्रथम विश्वसनीय टीका उपलभ्यते। आचार्य वाचस्पतिमिश्रेण सर्वेषु दर्शनेषु तद्दर्शनानुरूपं ग्रन्थः टीकाश्च लिखिता। तथैव भाष्यकारोऽपि प्रस्तुत टीकायां पतञ्जलि व्यासाभ्यां प्रतिपादित दार्शनिक मान्यतानां सिद्धान्तानां सारगर्भितरूपेण प्रतिपादनं कृतम्। आचार्य विज्ञानभिक्षुणा व्यासभाष्योपरि वार्तिक टीका लिखिता। भिक्षुमहोदयानामपि योगसिद्धान्तानां प्रतिपादनं योगसारसंग्रह नामके ग्रन्थे सर्वतन्त्र स्वतन्त्ररूपेण कृतं। योगाचार्यपरम्परायाम् एतेषां महत्त्वपूर्णं स्थानं वर्तते। इत्थं योगाचार्यपरम्परायां नैके आचार्याः प्रादुर्भूताः, यथा पातञ्जलरहस्यकारः आचार्यराघवानन्द सरस्वतीः, योगसूत्रवृत्तिकारः भावा गणेशः, सदाशिवेन्द्रः, रामानन्दयतिः, भूजः, स्वामिनारायण इत्यादयः। इदानीं पातञ्जलियोगग्रन्थस्य संक्षिप्तः परिचयः अत्र दीयते। इदानीं च योगशास्त्रं चिकित्साशास्त्रं वत् चतुर्व्यूहरूपेण प्राप्यते। यथा हि चिकित्साशास्त्रं रोगः रोगहेतुः आरोग्यं भैषज्यम् इति चतुर्व्यूहरूपेण दृश्यते, तथैव च इदं योगशास्त्रमपि भवरोगचिकित्सारूपम् आविर्भूतम् अस्ति। हेयः हेयहेतुः, हानं तथा च हानोपायः इति विवेकख्यातेरन्तरम् अविद्यानिवृत्तिर्भवति। तन्निवृत्तो आत्यान्तिको द्रष्टृदृश्यसंयोगो हानं भवति, तदेव च मानवः कैवल्यपथं गच्छति। इदं च पातञ्जलियोगशास्त्रं समाधि साधन विभूति कैवलाख्यपादचतुष्टयेन रूपेण सुविदितम् अस्ति। प्रथमे समाधिपादे 51 सूत्राणि निबद्धानि सन्ति। तत्र प्राधान्येन समाधिस्वरूपं चित्तभूमिभेदाः, योगोद्देश्यं, तद्लक्षणं, चित्तवृत्तिभेदाः, तन्निरोधोपायभूताभ्यासवैराग्यं, चित्तस्थिति उपायः, संप्रज्ञात असंप्रज्ञातभेदो द्विविधो योगः, अवान्तरभेदः, ईश्वरनिरूपणं, प्रमाणप्रभाववाचको उपासन तत्फलानि च प्रतिपादितम् अस्ति। द्वितीये साधनपादे 55 सूत्रमण्डितैः कैवल्यसाधन सम्यक् दर्शन साधन योग साधनानां प्रतिपादनं वर्तते। क्लेशतनुकरणद्वारा योगसाधनीभूतः क्रियायोगः वर्णितः। क्लेशकर्म विपाकः तेषां हेयत्वप्रयोजकं दुःखरूपत्वं प्रतिपादितं। हेयत्तदहेतुमोक्षः तदहेतवे चत्वारो व्यूहा वर्णिता। योगं प्रति बहिरङ्गसाधनीभूतं यमनियमादिपञ्चकं सवान्तरं फलं वर्णितं। तृतीयः विभूतिपादः 55 सूत्रेण गुम्फितं वर्तते। धारणादित्रयं योगं प्रति अंतरंग साधनीभूतं संयम वर्तते। संयमेश लक्ष्यः परिणामभेदः प्रतिपादिता। संयमेन अतीतानागतं ज्ञानं भुवनज्ञानं कायव्यूह ज्ञानादिरूपा विभूतयः वर्णिता। इन्द्रियजयादिरूपः साक्षात् योगांगभूताः सिद्धयः निरूपिता। योगफलभूताः तारक संगीत विवेक ज्ञान सिद्धयः वर्णिता। चतुर्थे कैवल्यपादे 34 सूत्राणि गुम्फितानि सन्ति। पादेस्मिन् या पूर्वमुक्ताः सिद्धयस्तासां
नानाविधजन्मादिकारणप्रतिपादनद्वारेणैव बोधयति। सूत्रं लिखितम् अस्ति जन्मौषधि मंत्रतपः समाधिजा सिद्धयः काश्चन जन्मनिमित्ता एव सिद्धयः यथा पक्षादीनाम् आकाशगमनादयः यथा कपिलमहर्षि प्रभृतीनां सिद्धप्रवृत्तयः पादेष्विन् योगिनस्त्रिविधः कर्मं प्रतिपाद्यते अन्ते च कैवल्यस्वरूपम् आह पुरुषात् शून्यानां गुणानां प्रतिपरसर्वः कैवल्यं स्वरूपप्रतिष्ठा वा चित्तशक्तिरिति। अर्थात् चित्तशक्ति वृत्तिसारूप्य निवृत्तो स्वरूपमात्रे अवस्थानं कैवल्यम् इति इत्थं पादेष्विन् वर्णितम्। वैदिकवाङ्मये योगशब्दस्य बाहुल्येन प्रयोगः कृतः यतो हि योगो जीवनस्य सर्वोत्कर्षप्राप्तिः सर्वोत्तमं साधनमस्ति। सृष्टिकालादेव विश्वजनहितकार्यस्य योगशास्त्रस्य प्रचारः प्रसारः अभवत्। अतएव अविच्छिन्नरूपेण प्रचलितस्य योगस्य ग्रन्थरूपेण साङ्गोपाङ्गव्याख्यां कर्तुं भगवान् पतञ्जलिः प्रावर्तते। योगसूत्रग्रन्थस्य प्रथमे सूत्रे अथ योगानुशासनमिति उपस्थाप्य द्वितीयसूत्रं योगश्चित्तवृत्तिनिरोधः व्यालिखित्। चित्तं खलु क्षिप्तं मूढं विक्षिप्तम् एकाग्रं निरुद्धं चेति पञ्चविधं भवति। चित्तस्य तत्तदवस्था प्रापिका भूमो भवति। विक्षिप्ते चेतसि विक्षेपभूतः समाधिर्न योगपक्षे प्रवर्तते। एकाग्रे चेतसि यथा भूतोऽर्थः प्रतीयते तेन क्लेशाः क्षीयन्ते कर्मबन्धनानि च शिथिलानि भवन्ति निरोधः च सविमुखं करोति स खलु सम्प्रज्ञातयोगः वर्तते। अयमेव वितर्कानुगतः विचारानुगतः आनन्दानुगतः अस्मितानुगतश्चेति चतुर्विधः सर्वासां वृत्तीनां निरोधेऽस्ति। असम्प्रज्ञातनामको द्विविधो योगः अयमेव समाधिशब्देन उच्यते। चित्तवृत्तयः वृत्तयः पञ्चविधा क्लिष्टा अक्लिष्टा वर्तन्ते। तासु प्रमाणवृत्ति विप्रियवृत्ति विकल्पवृत्ति निद्रावृत्ति स्मृतयः इति वृत्तिश्चेति। वृत्तिनिरोधेन आत्मनः स्वरूपं शुद्धं बुद्धं मुक्तं च भवति इति अभ्यासवैराग्याभ्यां तन्निरोधः इति सूत्रयित्वा वृत्तिनिरोधः समाख्यातवान्। योगस्य शत्रूणां व्याध्यादीनां तदसा भूतानां दुःखादीनां दूरी निराकरणाय सर्वेषां साधकानां कृते अभीष्टस्य प्रबोधनाय तत्परिशीलनं परम् आवश्यकं वर्तते। चित्तं हि अत्यन्तं कोमलं वस्तु अस्ति। यादृशं चित्ते प्रतिबिम्बितं भवति चित्तमपि तादृशमेव जायते। अतः चित्तस्य प्रसादनार्थं योगदर्शने चतुर्विधा शुद्धिप्रक्रिया वर्णिता अस्ति। सुखीजनेषु मैत्रीभावनयाः दुःखीजनेषु करुणभावनयाः पुण्यशालिषु मुक्तिभावनायाः अपुण्यशालिषु जनेषु उपेक्षाभावनायाः प्रकाशेन चित्तस्य शुद्धीकरणं नितान्तम् आवश्यकम् अस्ति। अव्यवस्थितासु चित्तवृत्तिषु श्रेष्ठतरः श्रेष्ठतमविषयाणां सेवनेन गन्धादीनां विषयाणां दोषदर्शनात् वैराग्ये जाते सति विशोकः मनसः प्रवृत्तिरुत्पद्यते। अनेन प्रकारेण पातञ्जलयोगस्य समाधिपादे समाहितचित्तानां साधकानामेव सर्वप्राप्तव्यप्रदो योगः उपदिष्टः। एतादृशस्य समुष्टाननेन चित्तवृत्तयः निष्ठा भवन्ति। समाधिभेदः अत्र सम्प्रज्ञात असम्प्रज्ञातरूपेण। सम्प्रज्ञातयोगः सम्यक् प्रज्ञायते साक्षात् क्रियते ध्येयम् अस्मिन् निरोधविशेषरूपे योगः इति सम्प्रज्ञातो योगः। वस्तुतः सम्प्रज्ञातयोगः चित्तस्य एकाग्रावस्थायां नाम वर्तते किन्तु आलम्बनं विषयभेदस्य कारणम् अस्य सम्प्रज्ञातयोगस्य कर्माङ्गानि वितर्कविचारानन्दाश्रिताख्यानि प्रतिपादिकानि वर्तन्ते। वितर्कविचारानन्दाश्रितारूपानुगमात् सम्प्रज्ञातः। सम्प्रज्ञातस्य तत्र विविधः भेदाः अत्र प्रयुक्ताः। वितर्कः विचारः आनन्दः अस्मितारूपेण। विशेषेण तर्कणम् अवधारणं स्थूलस्येति वितर्कः वर्तते तेन सहायकृतो निरोधः स वितर्कः। विशेषेण चरणं सूक्ष्मवस्तुपर्यन्तमिति विचारः तेन सहायकृतो निरोधः स विचारः। चित्तस्य एकाग्रता सानन्दमपि विहाय कारणीभूता बुद्धिः आत्मनः सहेकात्मा इव तिष्ठति। तत्र तयोः संयोगः इव अभेदा अवभाषकः स अस्मिता सम्प्रज्ञात स्वीक्रियते। अतः विवेकख्याति इति अस्मिन्नेव समादो जायते। अतएव अपरः योगः असम्प्रज्ञातः। असम्प्रज्ञातकाले ज्ञाता ज्ञानं ज्ञेयमिति त्रिपुटीभेदः न बुध्यते। यथा लवणं जले निक्षिप्य जलमयो भवति तद्वद्देव चित्तवृत्तयश्चापि ब्रह्मणलीना जायन्ते। एषः निरालम्बनो समाधिः वर्तते। अस्मिन् समाधौ वृत्तयः न तिष्ठन्ति। एतस्याम् अवस्थायां द्रष्टा पुरुषः स्वस्वरूपे अवस्थितो भवति। तदा पुरुषः स्वरूपमात्र ज्योति अमलः केवली च भवति। असम्प्रज्ञातः द्विविधः। प्रथमतया भवप्रत्ययः द्वितीय उपायप्रत्ययश्चेति। भवप्रत्ययो विधेयानां देवानाम् उपायप्रत्ययः योगिनां भवति। इत्यमेव अयम् असम्प्रज्ञातसमाधि योगिभिः नैकैः उपायैः प्राप्यते। अतएव उपायप्रत्ययः असम्प्रज्ञातः समभिधीयते। ईश्वरतत्त्वनिरूपणं भगवता पतञ्जलिना कृतं। क्लेशकरं विपाकाशे अपरामृष्टः पुरुषविशेष ईश्वर इति सूत्रेण अतएव साङ्ख्ययोगयोः सामान्यतः साम्यं वर्तते। साङ्ख्ये च केवलं प्रकृतिपुरुषावेव स्वीक्रियते। परं
प्रकृतिपुरुषातिरिक्तं किमपि तत्त्वं न स्वीक्रियते। अतएव चेतनात्मकस्य पुरुषस्य यानि वैशिष्ट्यानि सन्ति तानि ईश्वरेऽपि भवन्त्येव। परन्तु पुरुषेषु अविद्या रागद्वेषाभिनिवेशाः क्लेशाः व्यावहारिकरूपेण भवन्ति। ईश्वरतत्त्वस्य अविद्यया अस्मिताया रागेण द्वेषेण अभिनिवेशेन च कदाचित् अपि संसर्गो नासीत्, न वर्तते, न च कदाचिदपि भविष्यति। यत्र क्लेशाः भवन्ति तत्र सत्वरजस्तमसां प्रभावतः कर्माणि विधीयन्ते। लिखितम् अस्ति, अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभम्, अतः कर्मणां विपाकत्वेन सुखानि दुःखानि च प्राप्यन्ते। ईश्वरः क्लेशादीनाम् अत्यन्ताभावनान् भवति, अथ च असङ्गोऽयं पुरुषः इति श्रुतिश्चापि क्लेशकर्म विपाकाशये ईश्वरस्य अपरामृष्टतां साधयति। यतः पुरुषत्वाभावः भोक्तृत्वं प्रतिपादितम् अस्ति। अनश्नन् इति कथनेन ईश्वरस्य भोक्तृत्वाभावः सिद्ध्यति। ईश्वरविषये च श्रुतिः अस्ति, पराशयशक्ति विविधेव सूर्यते, तथा च ईश्वरस्य तत्र सत्वता सिद्ध्यति। अयम् ईश्वरः सर्वदेव भवति, प्रलये चापि ज्ञानेच्छा कृत्यमान् भवति। लिखितं चापि, यः सर्वज्ञः स सर्ववित्। इत्थमेव ईश्वरस्य नित्यमेव अनादिकालतो अनन्तं कालं यावत् ईश्वरत्वं भवति। अयम् ईश्वरः कदापि परामिष्टो न भवति इति ईश्वरस्य सार्वभौमिकता अप्रत्यहता भवति। उत्पत्तिञ्च विनाशञ्च भूतानामागतिं गतिं वेति विद्याम् अविद्याञ्च स वाच्यो भगवान् इति योगदर्शने भगवानेव ईश्वरत्वेन स्वीक्रियते तरामिति। क्लेशाः क्लेशन्ति पुमांसम् इति क्लेशाः। क्लेशाः बन्धकरा भवन्ति। भगवान् पतञ्जलिः सूत्रयामास, अविद्यास्मिता रागद्वेषाभिनिवेशा पञ्चक्लेशा। अविद्यात्वेनैव मिथ्याज्ञानं निर्दश्यते, अस्मितात्वेन च अहङ्कृतिः प्रतिपादिता भवति। अद्य मया एतानि सुखानि प्राप्यन्ते, कालान्तरे चापि एतानि भविष्यन्ति, न वेति तेषां सुखानाम् अपहरणम् अयमेवात्र अभिनिवेशत्वं भजते। इमे पञ्चापि क्लेशकराः सन्तीति पञ्चक्लेशाः प्रोच्यन्ते। एतेषु अविद्यायाः प्राधान्यं वर्तते। सूत्रकारेण सूत्रितमस्ति, अविद्या क्षेत्रम् उत्तरैषां प्रसुप्तं तनु विक्षन्नोदाराणाम्। अविद्येव एतेषाम् अस्मिता रागद्वेषाभिनिवेशानां जननी भवति। क्षीणमाणायां च अविद्यायाम् इमे क्लेशाः स्वयम् एव क्षीयन्ते। लिखितं चापि, ज्ञानाग्निः सर्वकर्माणि भस्मात्सा कुरुतेर्जनः। इत्थमेव श्रुतिरस्ति, तरति शोक आत्मवित् इति। यतो धर्मेण अधर्मज्ञानस्य निवर्तकम् अस्ति। यथा सूर्यस्य प्रकाशे जाते सति अन्धतमः निवर्तते, तेनैव प्रकारेण तत्त्वज्ञाने जाते सति अविद्यात्मकम् अज्ञानं विनिवर्तते। अविद्या व्यपगमे हि अस्मिता रागद्वेषाभिनिवेशाः सर्वथा व्यपगच्छन्ति। अतः एव एतेषां क्षेत्रत्वेन अविद्या अङ्गीक्रियते। इयम् अविद्या भगवता पतञ्जलिनाम् अनित्यः अशुचि दुःखानाम् आत्मसु नित्यशुचि सुखात्मख्याति अविद्या इति सूत्रेण निर्दर्श्यते। अर्थात् यद्वस्तु पारमार्थिकरूपेण यत् स्वरूपात्मकं भवति तद्वस्तु तद्वैपरीत्येन ज्ञायते। यमेव क्लेशजननी मिथ्याज्ञानात्मिका अविद्या भवति इति। योगाङ्गेषु तत्र यमस्वरूपवर्णनम् अत्र क्रियते। वित्थानचित्तोऽपि केन प्रकारेण योगी भवितुं शक्नुयात् तदर्थं भगवता पतञ्जलिनां योगाङ्गानां निरूपणं कृतं। तेषु अष्टाङ्गेषु असमाहितचित्तानां कृते पञ्चयोगाङ्गानि निर्दिष्टानि वर्तन्ते। समाहितचेतसां कृते च त्रीणि योगाङ्गानि निर्दिश्यन्ते। योगाङ्गानि यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधि रूपाणि सन्ति। प्रथमं योगाङ्गं यमनाम्ना व्यवह्रियते। तत्र महर्षि पतञ्जलिनां स्वीकृतेषु यमेषु अहिंसा प्रथमा स्वीकृता वर्तते। अहिंसाया परिभाषा यद्यपि तेन कुत्रापि नैव कृता अस्ति, तथापि अहिंसा प्रतिष्ठा साधनाया फलतया वैरताग्यं स्वीचकारः। द्वितीयं सत्यं। सत्यं यमेषु द्वितीयमिति स्वीक्रियते। सत्यविषये यथा हि केचित् अपि इन्द्रिये साक्षात् कृतश्च तथ्यश्च तथैव प्रकाशनं सत्यमिति व्याख्यानमेव स्वीकृतं भवति इति। अतएव योगसूत्रभाष्यकृतव्यासोऽपि सत्यं यथार्थे वाङ्मनसि, यथा दृष्टं यथा अनुमितं यथा श्रुतं तथा वाङ्मनश्चेति परत्र स्वबोधः संक्रान्तये वाग्युक्ता सा यदि न वंचिता भ्रांता वा प्रतिपत्ता वन्द्यः वा भवेत् इति व्यासभाष्ये अस्तेयरूपेणापि यमस्य तृतीय पदं वर्तते। भाष्यकारो व्यासो वदति, शास्त्रव्यवस्थानुसारं परकीयस्य द्रव्यस्य स्वीकाराभावो अस्तेयं वर्तते। न केवलं चौर्यविरतिमात्रं परमग्रहणीयविषये अस्पृहारूपम् अर्थात् ग्रहणकामनापि कर्तव्यास्तन्मते स्वीकृतं। ब्रह्मचर्यविषयेपि कथयन्ति, तत्र गुप्तेन्द्रियस्योपस्थस्य संयमं ब्रह्मचर्यं तथा स्वीकरोति। ब्रह्मचर्यं गुप्तेन्द्रियस्य उपस्थस्य संयमः इति कथयन्ति। अपरिग्रहविषये संग्रहशीलता यदि तीव्ररूपेण प्रसरति तदा विदितव्योऽपि जनः सुतरां दुष्यति। अतः योगदर्शने योगाङ्गभेदः स्वरूपेण निरूपितो अस्ति। अत्रैव द्वितीयः तत्र नियमः वर्तते। नियमान् प्रतिपादितः भगवता पतञ्जलिना सूत्रितं शौचसन्तोषतपस्वाध्यायेश्वरप्रणिधानानि नियमः। एतेषु नियमेषु प्रथमः नियमः शौचरूपेण स्वीक्रियते। स च नियमः द्विधा भवति।
बाह्याभ्यन्तरभेदाभ्यां यथा मृतजलादिभिः या शुद्धि विहेति स शौचः बाह्यो भवति। शास्त्राणाम् अनुशीलनेन भावेषु या शुद्धिर्भवति सा अभ्यन्तरशुचिः भावशुद्धिः प्रोच्यते। संतोषविषये संतोषपदं स्पष्टीकृता व्यासेन प्रोक्तम् अर्जनादिकर्मसु नेकविधदोषदृष्ट्या समये समये यत् किञ्चिदपि अवलोकयति प्राप्नोति च तथैव सर्वतः सन्तुष्टो भवति न कथञ्चिदपि कदाचिदपि कुर्द्यति अयमेव सन्तोषनामको नियमो भवति। तपः द्वन्द्वसहिष्णुता तपः प्रोच्यते। साधकः मौनव्रतम् आलम्बते, बुभुक्षां सहते, पिपासां सहते, चान्द्रायणादिव्रतानि कुरुते, काष्ठमौनादीनि च आचरति स तपस्वी भवति। स्वाध्यायः व्यासभाष्ये स्पष्टीकृतं यत् मोक्षशास्त्राणाम् अनुशीलनं प्रणवादिमन्त्राणां समुपासनम् अनुशीलनं मोक्षोपि योग्यत्वात् स्वाध्यायत्वेन स्वीक्रियते। ईश्वरप्रणिधानं किं पातञ्जलसूत्रानुसारेण क्लेशकरं विपाकाशे अपरामृष्टपुरुषविशेषो शुरो भवति। तस्मै यानि यानि शास्त्रविहितानि कर्माणि अस्माभिर्विधीयन्ते तानि सर्वाणि परमात्मने समर्पयन्ते। अग्रे तत्र अष्टाङ्गेषु प्राणायामः स्वरूपं वर्तते। प्राणायामस्य लक्षणं कुरुता भगवता पतञ्जलिना सूत्रितं तस्मिन् सति श्वासप्रश्वासयोर्गतिविच्छेदः प्राणायामः। तस्मिन् सति इत्यनेन आसनं जये सति वायुं श्वसनप्रक्रियायाम् अन्तर्विधीयते। सा क्रिया श्वासनाम्नः व्यवह्रियते। अथ च कोष्ठस्थस्य वायोः बहिः निस्सारणं विधीयते। इत्थं श्वासप्रश्वासयोर्गति अवरुद्धा स्यात् सेवस्थितिः प्राणायामत्वेन निर्दिश्यते। योगिनां कृते प्राणायामस्य परमा आवश्यकता भवति। यावत् कालपर्यन्तं प्राणायामाभ्यासो न विधीयते तावत् कालपर्यन्तं विवेकज्ञानस्य आवरणं नापगच्छति। धारणाध्यानसमाधीनाम् अपि अत्र वर्णनं वर्तते। देशबन्धचित्तस्य धारणा निरुद्धं चित्तं कस्मिंश्चित् देशे बद्धं भवति तदानीन्तनीं स्थितिः धारणा प्रोच्यते। हृदयकमले नासिकायाः अग्रभागे जिह्वायाः अग्रभागे आभ्यन्तरेषु स्थानेषु चित्तस्य स्थितिकरणं धारणा भवति। ध्यानविषयेपि भगवान् पतञ्जलि सूत्रयामास। तत्र प्रत्येकतानता ध्यानम् इति कथनेन धारणादेशे यस्य स्वरूपस्य स्थैर्येण चित्तं विधीयते तद्विषयकः यो बुद्धिबोधो नैरन्तर्येण भवति स बुद्धिबोधः प्रचलित। 12 प्राणायामकालपर्यन्तं नाभिचक्रे हृदये ब्रह्मरन्ध्रे वा हृदपुण्डरीके वा एकस्वरूपनिष्ठं चिन्तनं नैरन्तर्येण प्रचलित सा धारणा भवति। 12 धारणाश्च ध्यानत्वेन सम्पद्यते। व्यासभाष्ये प्रत्येकतानतायाः तात्पर्यं प्रत्ययानन्तरेण अपरामृष्टस्य सदृशप्रवाहस्य स्थितिरेव ध्यानं प्रोच्यते। समाधिविषये भगवान् पतञ्जलिः सूत्रयामास। तदेवार्थमात्रनिर्भासं स्वरूपशून्यमेव समाधिः। सूत्रमिदं भगवान् व्यासः भाष्यरूपेण कथयति। ध्यानमेव ध्येयकारानिर्भासं प्रत्यात्मकेन स्वरूपेण भवति। ध्येयस्वरूपवशात् तदा समाधि इति उच्यते। अर्थात् यत् स्वरूपं ध्यायते तत्स्वरूपं निश्शेषरूपेण भासते। अहं ध्याता इत्यादिकं नैवं चिन्तयेत्। यद्यपि योगः समाधिः स्वरूपशून्यतां निर्दिश्यते परमिह योगाङ्गभूतस्य समाधेः स्वरूपं निर्दिष्टम् अस्ति। यदा योगस्वरूपं समाधिस्तद्विधा विभज्यते सम्प्रज्ञात समाधि असम्प्रज्ञातिश्चेति। सम्प्रज्ञातः वितर्कविचारानन्दास्मृतानुगात् चतुर्धा विभज्यते। असम्प्रज्ञात समाधिश्च उपायप्रत्ययो भवप्रत्ययश्चेति द्विधा विभज्यते। समाधेः फलं कैवल्यम् अस्ति। कैवल्यस्वरूपम् अत्र निगद्यते। कैवल्यस्य भावः कैवल्यं पंचविंशतितत्त्वेषु पुरुषतत्त्वमेव कैवलं चेतनतत्त्वं भवति। प्रकृते प्राकृतानि महदादीनि सर्वाणि तत्त्वानि सुखदुःखमोहप्रदानि सत्त्वरजस्तमोमयानि भवन्ति। केवलं चेतनत्वं पुरुष एव केवलो भवति। स एव यावत् कालपर्यन्तम् अव्यक्तादिभिः सह स्वत्वम् आवाहयति तावत् कालपर्यन्तं तेषां दुःखेन दुःखितो सुखेन सुखिताञ्च अधिगच्छति। परं यदा स्वीयां निर्गुणतां निराकारतां ज्योतिर्मयतां चेतनतां च जडतत्त्वेभ्यः सर्वथा पार्थक्यं भजमानो परिचिनोति ततः प्रवृत्तिर्स्वानुभूतिर्जायते। इति कृत्येव महर्षिणां पतञ्जलिना सूत्रितं तदा दृष्टु स्वरूपे अवस्थानम् इति समाधिवेलायां स्वस्वरूपावस्थायां सम्पद्यते तदनन्तरं कैवल्यं जायते। केवलस्य स्वरूपं भगवता पतञ्जलिना सूत्रितं पुरुषार्थशून्यानां गुणानां प्रतिप्रसरः कैवल्यम्। यदा तत्त्वज्ञानं जायते विवेकख्यातिश्च भवति तदेव पुरुषार्थशून्यता सम्पद्यते। पारमार्थिकरूपेण च आत्मा नित्यमेव मुक्तो भवति। अतएव भगवान् कपिलश्चापि सूत्रयति विमुक्तमोक्षार्थं स्वार्थं वा प्रधानश्च। कैवल्यपादस्य अन्तिमसूत्रेणापि कैवल्यस्य स्वरूपं योगस्य उद्देश्यं प्रतिपादितम्। एतद् अनुसारेण पुरुषार्थसंहितानां सत्त्वादिगुणानां चरिताधिकाराणां सत्तां
तेषाम् अव्यक्तप्रकृतौ प्रतिपर्शवः लयो वा जायते एतदेव कैवल्यम्। अतः कैवल्यप्राप्तिरेव योगस्य उद्देश्यं। पुरुषस्य सदा एकाकित्वं केवलत्वं निरूपाधिकत्वं च इति रूपेण अवस्थामेव कैवल्यम्। अभिप्लवा विवेकख्याति इति दृढा भवति तदा जीवनावस्थायामेव वर्तमान एव शरीरे कैवल्यावस्थानुभूयते। सा अवस्था जीवनमुक्ति इति उच्यते। प्रातर्विवेकख्यातिः योगिनः प्रारब्धकर्मसमाप्त्यानन्तरं शरीरपातो जायते तदा विदेहमुक्ति विदेहकैवल्यं वा जायते। इत्थम् अत्र पाठशालायां योगस्वरूपं भिन्नभिन्नरूपेण अत्र मया निगदितम्। अत्र सर्वत्र भारतीयवाङ्मये यत्र कुत्रचिदपि तत्र योगशास्त्रस्य चर्चा कृता। तत्र संक्षिप्तेन उदाहरणेन च मया अत्र भवतां समक्षं प्रस्तुतम्। इत्थं यद्यपि योगशास्त्रे बहूनि अत्र तत्त्वानि यथा 26 तत्त्वानि वर्तन्ते, तेषाम् अत्र निरूपणं समयाभावेन नैव कृतं। परं ये मुख्याः अंशाः पातञ्जलियोगदर्शने प्रतिपादिताः आसन्, यथा अथ योगानुशासनं सूत्रं योगश्चित्तवृत्तिनिरोधः, अत्र पंचवृत्तीनाम् उल्लेखः सम्यक् रूपेण नैव मया कृतः। अतएव पंचक्लेशाः, समाधिभेदाः, संप्रज्ञात असंप्रज्ञातस्य तत्र विस्तरेण अत्र चर्चा कृता। कैवल्यस्वरूपम् अपि अत्र चर्चितम्। एवं च अष्टांगेषु यम नियम प्राणायाम धारणा ध्यान समाधीनां केवलम् अत्र उल्लेखः क्रियते। तथा च ईश्वर विषयेपि यथा सांख्येपि तत्र पुरुषः स्वीक्रियते, अत्र पुरुषविशेषः ईश्वरः योगदर्शने वैशिष्ट्यं वर्तते। तस्यापि अत्र प्रतिपादनं भवतां समक्षम् अत्र मया कृतम्। अतएव कथनस्यास्य तात्पर्यं मदस्ति योगशास्त्रं जीवने महत् उपयोगितरं वर्तते। सर्वे अधुना योगशास्त्रं तत्र अङ्गीकुर्वन्ति। यथा पूर्वमेव मया कथितं, सर्वत्र देशेषु विश्वेस्मिन् इदानीं योगशास्त्रस्य महत्त्वं सर्वे स्वकीये जीवने आसनरूपेण वा ध्यानरूपेण वा तथा च भोज्यरूपेण वा कथं करणीयम् इति जनाः उत्सुकाः सन्ति। विश्वविद्यालयेषु अनेकासु संस्थासु जनाः तत्र योगे संलग्नाः सन्ति एव। अतएव योगशास्त्रम् अतीव महत्तरं वर्तते। कुत्रापि योगशास्त्रं प्रति कस्यापि अन्य शास्त्रस्य तत्र मतभेदो नास्ति। अतएव योगशास्त्रं स्वजीवने अवश्यमेव अनुकरणीयम् इति। धन्यवादः।